सरलमधुकृद्वृन्दे वृन्दावने तमनोहरे पशुपशिशुभिः साकं वसानुपालनलोलुपः हलधरसखो देव श्रीमन् विचेरितधारयन् गवलमुरलीवेत्रं नेत्राभिरामतनुद्युतिः विहितजगति रक्षं लक्ष्मीकराम्बुजलालितं ददति चरणद्वन्द्वं वृन्दावने त्वयि पावने किमिव न बभौ सम्पत् सम्पूरितं तरुवल्लरी सलिलधरणी गोत्रक्षेत्रादिकं कमलापते विलसदुलपे कान्तारान्ते समीरणशीतले विपुलयमुनातीरे गोवर्धनाचलमूर्धसु ललितमुरलीनाद सञ्चारयन् खलु वात्सकं क्वचन दिवसे दैत्यं वसाकृतिं त्वमुदैक्षताः रभसविलसत्पुच्छं विचायतोऽस्य विलोकयन् किमपि बलितस्कन्दं रन्ध्रप्रतीक्षमुदीक्षितं तमथ चरणे विभ्रामयन् मुहुरुच्चकैः कुहचनमहावृक्षे शिक्षेपितक्षतजीवितम् निपतति महादैत्ये जात्या दुरात्मनि तत्क्षणं निपतनजुवक्षुण्णक्षोणीरुहक्षतकानने दिवि परिमिलद्वृन्दाः वृन्दारकाः कुसुमोत्करैः शिरसि भवतो हर्षात् पश्यन्ति नाम तदा हरे सुरभिलतमामूर्ध्वं कुतः कुसुमावली निपतति तवेत्युक्तो बालैः सहेलमुदैरयः झटिति धनुजक्षेपेणोर्ध्वं गतस्तरुमण्डलात् कुसुमनिकरसोऽयं नूनं समेति शनैरिति क्वचन दिवसे भूयस्तरे परुषातपे तपनतनया पातुं गता भवदादयः चलितगरुतं प्रेक्षामासोद्भकं खलु विस्मृतं क्षितिधरगरुच्छेदे कैलासशैलमिवापरं पिबति सलिलं गोपव्राते भवन्तमभिद्रुतः स किल निखिलन्नग्ने प्रख्यं पुनर्द्रुतमुद्वमन् दलयितुमगात्रोट्या कोट्या तदाशु भवान् विभो खलजनभिदा चुञ्चुश्चञ्चू प्रगृह्य दधारतं सपदि सहजां सन्द्रष्टं वामृतां खलु पूतनाम् अनुजमघमप्यग्रे गत्वा प्रतीक्षितुमेव वा शमननिलयं याते तस्मिन् बके सुमनो गणीं किरति सुमनो वृन्दं वृन्दावनात् गृहमय्यताः ललितमुरलीनादं दूरान्निशम्य वधूजनैः त्वरितमुपगम्या राधा रूढमोदमुदीक्षितः जनितजननी नन्दानन्द समीरणमन्दिरा प्रतितवसते शौरे दूरीकुरुष्व ममामया।